ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितेष्वपि मत्वर्थीयप्रकरणे वयं स्मः। मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे वयं सर्वादौ तत्र संख्यायाः गुणस्य निमाने मयट् इति सूत्रे उदाहरणं दृष्टवन्तः। तत्र यवानां द्वौ भागौ निमानम् अस्य उदश्विद्भागस्य द्विमयम् उदश्वित् यवानाम् इति तत्र द्विमयम् इति उदाहरणम् अस्माभिः साधितं। ततश्च तत्रोक्तं गुणस्य इति किं, द्वौ व्रीहियवौ निमानम् अस्य उदश्वितः। अत्र एकः एव तत्र मूल्यद्रव्यत्वेन यवः एव नास्ति, व्रीहिः अपि वर्तते। नाम एकः एव तत्र भागः एकस्य एव द्रव्यस्य नास्ति। अत्र द्वौ द्रव्यौ भिन्नभिन्न, नाम मूल्यद्रव्ये अत्र द्वे स्तः भिन्ने इति कृत्वा अत्र मयट् प्रत्ययः न भवति। अतः तत्र गुणस्य इति पदस्य ग्रहणं सूत्रे कृतं वर्तते इति भावः। तदनन्तरम् अस्माभिः निमाने इति किं, द्वौ गुणौ क्षीरस्य एकः तैलस्य द्विगुणं क्षीरं पच्यते तैलेन इति। अत्र मूल्यद्रव्यविषयः नास्ति इति कृत्वा मयडपि न भवति इति। तदनन्तरम् अस्माभिः तस्य पूरणे डट् इति सूत्रं तत्र पठितं। तत्र संख्येयार्थकसंख्यावाचिनः षष्ठ्यन्तात् प्रवृत्तिनिमित्तसंख्यायाः पूरणे वाच्ये डट् प्रत्ययः स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। तत्र पूर्यते अनेन इति पूर्णः अवयवः, नाम अवयवार्थः पूर्णशब्दस्य अस्माभिः दृष्टः। एकादशानां पूर्णः एकादशः इति उदाहरणं तत्र साधितं। तस्य स्त्रीलिङ्गे नपुंसकलिङ्गे अपि रूपं चिन्तितं। ततः नान्तादसंख्यादेर्मटु इति अग्रिमं सूत्रं तत्र अस्माभिः पठितं। तत्र नान्ता या संख्या परन्तु असंख्यादिः च सा संख्या यदि भवति तर्हि तत्र डटः मडागमः भवति। तदेव उक्तं, तत्र डटो मडागमः स्यात्। अतः पञ्चानां पूर्णः पञ्चमः इति प्रयोगः तत्र अस्माभिः साधितः। ततश्च तत्र प्रत्युदाहरणविचारः कृतः। नान्तात् इति किं, विंशतिः। अत्र नान्ता संख्या नास्ति, अतः मडागमः न भवति, परन्तु डडेव भवति इति तत्र अस्माभिः दृष्टम्। ततः असंख्यादेः इति किम्, एकादशः। तत्र दशन् इति शब्दः संख्यादिः वर्तते। दशन् इति संख्याशब्दः संख्यादिः वर्तते। एक इति संख्या शब्दः तस्य आदौ वर्तते। अतः तत्र डटः मडागमः न भवति इति प्रत्युदाहरणानि दृष्टानि। किञ्च अत्र यथा पञ्चमः इति सिद्ध्यति तद्वत् सप्तमः, अष्टमः, नवमः, दशमः इत्यादीनि रूपाणि अपि सिद्ध्यन्ति। किञ्च तस्य पूर्णडट् इत्यत्र यथा एकादशः सिद्ध्यति ततः द्वादशः, त्रयोदशः, चतुर्दशः, पञ्चदश इत्यादीनि अपि सिद्ध्यन्ति।
समीचीनं। तदनन्तरम् अस्माभिः षट् कतिपयचतुरान् थुक् इति तत्र सूत्रं पठितं। तस्य सूत्रस्य अर्थः दृष्टः यत् षष् कतिपयचतुर् इति एतेभ्यः डट् परतः यदा भवति तर्हि एतेषां थुगागमः भवति। एतेषां शब्दानां थुगागमः भवति इति तस्य अर्थः दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः च इत्थं दृष्टा। षट्कति थुकि ककार इति उकार उच्चारणार्थः कित्वात् अन्त्यादचः परः। तत्र कित्वात् अन्त्यादचः परः इत्यस्यां पङ्क्तौ परिष्कारः कर्तव्यः। कश्चन दोषः अत्र वर्तते सिद्धान्तगतः इत्यपि अस्माभिः उक्तम्। अन्तावयवः इति वाच्यं, कित्वात् अन्तावयवः इति वक्तव्यं। नाम षष् कतिपयचतुर् इत्येतेषाम् अन्तावयवत्वेन थुक् तिष्ठति। थुकः थ अवशिष्यते इति तु व्याख्यात्रा एव उक्तम् इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। अधुना तावत् तत्र अग्रिमः पाठः आरब्धः भवति। मत्वर्थीयप्रकरणस्यास्य तृतीयः पाठः अधुना आरब्धः भवति। अस्मिन् तृतीये पाठे वयं तदेव षट्कतिपयचतुरान् थुक् इति सूत्रमादाय तत्र विमर्शं करिष्यामः। तत्र षष्ठ इति उच्यते व्याख्यात्रा मूलेपि तत्र उक्तं षण्णां पूरणः षष्ठः इति। भवान् अस्यां पङ्क्तौ षष्ठः वर्तते। अथवा नगरे देवदत्तस्य गृहं षष्ठं वर्तते, अद्य षष्ठी तिथिः वर्तते। एवं रीत्या प्रयोगः अस्य व्यवहारे कर्तव्यः। पूर्णार्थकान्तप्रत्ययस्य पूर्णप्रत्ययान्तशब्दानां प्रयोगः अपि व्यवहारे कार्यः। अथवा कथं कार्यः इति मया कानिचन उदाहरणानि दृष्टानि। भवन्तः जानन्ति अपि, भवद्भिः कृताः अपि एते प्रयोगाः असकृत् स्युरेव, परन्तु पुनः तेषां स्मारणं भवतु एतदर्थं तत्र कानिचन वाक्यानि मया उक्तानि। कथयति अपदान्तत्वात् शस्य न जष्ट्वम् इति। नाम षष् इति शब्दः भवति मूलशब्दः, ततः डट् प्रत्ययः भवति, डटः अवशिष्यते, तस्य अपि च शश् इत्यस्य थुगागमः भवति। शश् थ अ तत्र कथयति अपदान्तत्वात् शस्य न जष्टुं। नाम शश इत्यस्य यः अन्ते षकारः वर्तते सः पदस्य अन्ते नास्ति, तस्य पदान्तत्वं नास्ति, अतः जष्टुमपि अत्र नास्ति। अस्य स्थाने डकारः जष्ट्वेन नायाति, अतः सः षकारः तथैव तिष्ठति। आम्, तर्हि थुकि सति का स्थितिः जाता? शश थ आ शश था इति स्थितिः जाता। शश था इत्यवस्थायां ष्टुनाष्टुः इत्यनेन सूत्रेण तत्र थकारस्य स्थाने थकारः, तवर्गद्वितीयस्य स्थाने टवर्गद्वितीयः भवति, ठकारः आगच्छति। षष् ठ षष्ठ, ततः सुप्रत्ययः सस्य रुत्वे विसर्गे सति षष्ठः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। ततः तत्र मूले कथितः इति प्रयोगः दत्तः वर्तते। तत्र व्याख्यात्र किमपि नोक्तम्, अस्माभिः अवलोकयिष्यते। कतीनां पूर्णः कथितः इति तत्र विशिष्टः एषः अपि तत्र प्रयोगः भवति।
सम्यक्। कतीनां पूर्णः इति कति षष्ठ्यन्तात् तत्र डट् प्रत्ययः कति डट् डटः अवशिष्यते कति कति इत्यस्य थुगागमः कित्वात् अन्तावयवः कति थ कतिथ सुप्रत्ययः सस्य ऋत्वविसर्गे सति कतिथः इति प्रयोगः सिद्धः भवति। प्रश्नार्थे इदम् उपयुज्यते पूर्णार्थकसंख्यायां। यथा अस्यां पङ्क्तौ देवदत्तः कतिथः, तत्र संख्याविवक्षा चेत् कतिथः इति वक्तव्यं। तत्र संख्याविवक्षां कुर्वन्तः अपि केचन कतमः इति प्रयोगं कुर्वन्ति, सः प्रयोगः न युज्यते। कतिथः इति वक्तव्यं। कतमः इत्यत्र तु डतमच्, स तु निर्धारणार्थे भवति, सः नास्ति अत्र। कतिथः तदा उत्तरं दद्मः आम् एषः षष्ठः, अथवा स्त्रीलिङ्गे एष तत्र अस्यां पङ्क्तौ लता कतिथी इति षष्ठी, अस्यां पङ्क्तौ मम मित्रं कतिथं, मम मित्रं षष्ठम्, एवं रीत्या अस्य प्रयोगः कर्तव्यः। समीचीनम्। ततः कतिपय इति शब्दः वर्तते, तत्र विग्रहः कथं, कतिपयानां पूर्णः इति विग्रहः, कतिपय इति षष्ठ्यन्तात् डट् प्रत्ययः कतिपय तस्य अपि च कतिपय इति शब्दस्य थुगागमः कतिपयथ कतिपयथ सुप्रत्ययः सस्य ऋत्वविसर्गे सति कतिपयथः इति रूपं सिद्धं भवति, मूले तद्दत्तं वर्तते। तदनन्तरं सूत्रे अग्रिमशब्दः भवति चतुर्। चतुर्थ आदौ तु डट् प्रत्ययः भवति, चतुर् तदनन्तरं तत्र चतुर् नाम चतुर् इत्यस्य थुगागमः चतुर्थ चतुर्थ। तत्र व्याख्याता कथयति अपदान्तत्वान् न रेफस्य विसर्गः इति। रेफः पदस्य अन्ते नास्ति अत्र, अतः तस्य विसर्गो न भवति। अतः चतुर्थ चतुर्था स्त्रीलिङ्गे चतुर्थी, नपुंसकलिङ्गे चतुर्थम् इत्येवं रीत्या रूपाणि ज्ञातव्यानि। अग्रे व्याख्याता तु वार्तिकस्य आरम्भं करोति, परन्तु कतिपयथः तत्र कतिथः एतदनन्तरं तत्र डडागमः कथं स्यात् इति उच्यते। यतः शश इत्यस्मात् डट् आगमः न, डट् प्रत्ययः, डटः विधानाय तु क्लेशः नास्ति, एवं खलु। यतोहि तत्र तस्य पूर्णे डट्, एतेन सूत्रेण एव शशशब्दात् डट् प्रत्ययः भवति। यतः तत्र उक्तं सङ्ख्यार्थकसङ्ख्यावाचिनः षष्ठ्यन्तात् प्रवृत्तिनिमित्तसङ्ख्यायाः पूर्णे वाच्ये डट् प्रत्ययः भवति। संख्यावाचकः षट्शब्दः अस्ति एव, अतः तस्य पूर्णे डट् इत्यनेनैव तत्र डट् सम्भवति। कति इत्यत्रापि डट् प्रत्ययः तस्य पूर्णे डट् इत्यनेन एव सम्भवति। कुतः? यतोहि कतिशब्दः अपि संख्यावाचकः, तस्य संख्यासंज्ञा वर्तते बहुगणवतु डतिसङ्ख्या इत्यनेन। समीचीनं। ततः तत्र कतिपय इति यः शब्दः तस्मात् थुक् न सिद्ध्यति। यतः कतिपयशब्दः संख्यावाचकः नास्ति, केचन इत्यस्मिन् अर्थे कतिपयशब्दः प्रयुज्यते, एवं खलु। तर्हि तत्र
डट् कथं स्यात् तत् कथयति। कतिपयशब्दस्य असङ्ख्यात्वे अपि अत एव ज्ञापकात् डट्। तस्य सङ्ख्यात्वं नास्ति, अतः पूर्वं तस्य पूर्णे डट् इत्यनेन तत्र डट् न प्राप्नोति। तथापि तत्र प्रकृतसूत्रे कतिपयशब्दः पठितः, अत्र अपि च तस्य थुगागमः विहितः डटि परतः। अतः तत्र डटि परतः थुगागमविधानसामर्थ्यादेव अत्र ज्ञायते यत् कतिपयशब्दादपि डट् प्रत्ययः भवति ज्ञापकबलेन इति समर्थव्यम्। ज्ञापकबलेन एव अत्र डट् प्रत्ययः भवति इति भावः। समीचीनम् इति अत्र वर्तते अस्य अर्थः। ततः तत्र चतुर् इत्यस्मात् शब्दात् तु डटः कृते समस्या एव नास्ति, यतः सः तु संख्यावाचकः शब्दः अस्ति। अतः मूले एषा स्पष्टता उक्ता ग्रन्थकारेण। अधुना वार्तिकं प्रति आगच्छति व्याख्याता। कथयति चतुर इति। मूले पश्यन्तु, वार्तिकमस्ति। चतुरश्चयतावाद्यक्षरस्य लोपश्च। क्वचित् चतुरश्चयतावाद्यक्षरलोपश्च एवमपि अस्य पाठः दृश्यते। तर्हि तत्र पदविभागः इत्थं ज्ञेयः। चतुरः इति प्रथमं पदं वर्तते, पञ्चम्यन्तं तत्। छयतौ इति प्रथमान्तं। छयतौ आद्यक्षरस्य इति षष्ठ्यन्तं। लोपः इति प्रथमान्तं, च इति अव्ययम्। छयतौ इत्यत्र समासः वर्तते। छश्च यच्च छयतौ इतरेतरयोगद्वन्द्वः भवति। आद्यञ्चैतदक्षरञ्च नैव आदिचैतद अक्षरञ्च आद्यक्षरं तस्य आद्यक्षरस्य। आद्याक्षरस्य इति नास्ति, आद्यक्षरस्य इत्यस्ति। आदि अक्षरस्य आद्यक्षरस्य लोपः। अर्थात् कोऽर्थः? वार्तिकस्य अर्थः व्याख्याता कथयति। वार्तिकमिदं नाम इदं वार्तिकं वर्तते। ततः कथयति चतुर्शब्दात् षष्ठ्यन्तात् पूरणे छयतौ स्तः। छ अपि च यत् इत्येतौ प्रत्ययौ भवतः। आद्यक्षरलोपश्च कथयति चतुर् इत्यस्मिन् शब्दे आद्यं यद् अक्षरं वर्तते तस्य लोपः च भवति। कथयति च इति सङ्घातस्य लोपश्च इत्यर्थः। नाम केवलस्य च इति अक्षरस्य एव न, च अ इति चकाराकाररूपसङ्घातः यः वर्तते तस्य लोपः भवति इति भावः। समीचीनम्। अतः अत्र चतुर् इत्यस्मात् शब्दात् छ प्रत्यये पक्षे रूपं भवति तुरीयः इति। चतुर्थः इत्यस्य यः अर्थः स एव अर्थः अस्यापि, तुरीयः। चतुर्णां पूर्णः इति विग्रहः कर्तव्यः। चतुर् इत्यस्मात् शब्दात् छ प्रत्ययः, छस्य इ आदेशः, चतुर् ईय मेलनेन चतुरीय। एतेन एव वार्तिकेन च इत्यस्य लोपः किमवशिष्यते? तुरीय। ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति तुरीयः इति रूपं सिद्धं भवति। स्त्रीलिङ्गे तुरीया, नपुंसकलिङ्गे तुरीयम्। तस्मिन्नेव अर्थे यत् इति प्रत्ययः अपि भवति। कस्मात्? चतुर् इति शब्दात्। चतुर् य मेलनेन चतुर्य इति जायते। ततः च इत्यस्य लोपः भवति। तुर्य इत्येव अवशिष्यते। सुप्रत्ययः सस्य ऋत्वविसर्गे सति तुर्यः इति लभ्यते। अतः चतुर्थः इति वक्तुं तुरीयः तुर्यः इति रूपद्वयम् अपि अस्माभिः तत्र वक्तुं शक्यते। समीचीनम्। ततः अस्मिन् वार्तिके एतावानेव विशेषः अत्र ज्ञेयः। तदनन्तरं तत्र अग्रिमं सूत्रं भवति बहुपूगगण, पुनः पठामि, क्षन्तव्यः, बहुपूगगणसङ्घस्य तिथुक् इति।
तत्र सूत्रे बहुपूगगणसङ्घस्य इति एकं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। तिथुक इति द्वितीयं पदं भवति, प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। ततः तत्र बहुपूगगणसङ्घस्य इत्यस्य विग्रहः ज्ञेयः। बहवश्च पूगश्च गणश्च सङ्घश्च बहुपूगगणसङ्घं तस्य बहुपूगगणसङ्घस्य समाहारद्वन्द्वः अत्र भवति। सम्यक्। बहुपूगगणसङ्घ व्याख्यातारं पश्यन्तु। ततः पूर्वमिदमपि अवगच्छन्तु अत्र किम् अनुवर्तते इति चेत् तस्य पूरणे डट् इत्यस्मात् सूत्रात् डट् इति अनुवर्तते सप्तम्यन्ततया। नाम सप्तमीं विभक्तिं गृहीत्वा। ततः तत्र कथयति, व्याख्याता कथयति, बहु पूग गण सङ्घ येषां डटि तिथुगागमः स्यात् इत्यर्थः। नाम डटि परतः तिथुक् इति आगमः भवति। तिथुकः तिथ् इति अवशिष्यते। ककारस्य इति संज्ञा भवति, उकारः तत्र उच्चारणार्थकः भवति। तदेव कथयन्नस्ति व्याख्यातः अग्रे। ककारः इति उकारः उच्चारणार्थः कथयति, कित्वात् अन्त्यादचः परः इति। अत्रापि वस्तुतः कित्वात् अन्तावयवः इति वक्तव्यम्। पुनः पुनः व्याख्यात्रा इदम् उच्यमानम् अस्ति। यद्यपि तत्र बहुपूगगणसङ्घ इत्यत्र यः अन्त्यः वर्तते अच तस्मात् परतः एव आगत्य तिष्ठति। परन्तु अन्त्यस्य अचः न खलु उक्तः एषः। कः? तिथुक्। एषः तु एतेषां शब्दानाम् उक्तः वर्तते। अतः शब्दानाम् अन्ते एषः भवति, अथवा शब्दानाम् अन्तावयवः एषः भवति इति वक्तव्यम् इति मम अभिप्रायः। उपरि तु असङ्गतिः अस्ति एव, यतः कित्वात् अन्ताद् अचः परः इति तत्र षट्कतिकतिवे चतुरान्धुक् इत्यत्र उक्तवान् खलु। तर्हि तथा चेत् षष्ठः इत्यत्र षकारोत्तरवर्तीयः अकारः तस्मात् परतः आगत्य थुक् तिष्ठेत्। अतः कित्वात् अन्तावयवः इति वक्तव्यम् इति मम चिन्तनम्। अस्तु, तर्हि सूत्रार्थः ज्ञातः। अग्रे तत्र मूले पश्यन्तु किमुक्तं, डटि इत्येव शेषपूरणेन सूत्रार्थः उक्तः। डटि इत्येव नाम डटि परतः बहुपूगगणसङ्घ इत्येतेषां शब्दानां थुगागमः भवति, नैव तिथुक आगमः भवति इति। सम्यक्। मूले कथयति, पूगगणसङ्घयोः नैव पूगसङ्घयोः असङ्ख्यात्वे अपि अत एव डट्। नाम तत्र पूगसङ्घ इत्यनयोः सङ्ख्यात्वं नास्ति, तर्हि डट् कथम् इति चेत् अत एव ज्ञापकात्। नाम अस्मिन् सूत्रे द्वयोः पाठसामर्थ्यादेव अत्र आभ्यामपि, नाम पूग अपि च सङ्घ इत्येताभ्यां शब्दाभ्यामपि डट् प्रत्ययः भवति इति अत एव ज्ञापकात्। नाम एतत् सूत्रज्ञापकबलात्। अन्यथा सः सङ्ख्यावाचकः नास्ति इति कृत्वा तस्य पूर्णे डट् इत्यनेन डट् प्रत्ययः न भवितुम् अर्हति। सः नाम पूगशब्दः सङ्घशब्दश्च इति भावः। समीचीनम्। ततः उदाह्रियते मूले बहुतिथ इत्यादि इति। तत्र विग्रहः कर्तव्यः, बहूनां पूरणः। बहु इति षष्ठ्यन्तात् तिथुक् क्षन्तव्यः डट् प्रत्ययः। बहु डट्, डटः अवशिष्यते, बहु अ। तदनन्तरं तिथुक् यः वर्तते तस्य आगमः अत्र भवति। बहुशब्दस्य तिथुकागमः भवति। बहु तिथ्
तिथुकः तिथ् इति अवशिष्यते। बहुतिथ् बहुतिथः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति बहुतिथः इति रूपं सिद्धं भवति। अग्रे व्याख्याता कथयति इत्यादीति। मूले पश्यन्तु। इत्यादि इत्युक्तम् अर्थात् अन्यानि अपि रूपाणि अत्र एवमेव साधनीयानि, तत्र तथा विशेषः नास्ति, नाम प्रक्रियागतः विशेषः नास्ति। तर्हि अग्रिमः शब्दः वर्तते पूग्। तर्हि तत्र पूगतिथः, पूगानां पूरणः, एवं खलु? कश्चन समूहविशेषः अथवा कश्चन अन्यः। पूगशब्दात् डट् प्रत्ययः, तस्य तिथुगागमः। पूगतिथ पूगतिथः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पूगतिथः इति रूपं सिद्धं भवति। समीचीनं। ततः गणतिथः, गणानां पूरणः। अत्रापि डट् प्रत्ययः, डटः तिथुगागमः, गणतिथः इति रूपं सिद्धं भवति। सङ्घतिथः, सङ्घानां पूरणः। सङ्घ डट् सङ्घ सङ्घतिथ सङ्घतिथ सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तत्र सङ्घतिथः इति प्रयोगः सिद्धः भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवं वतो ऋथुक् इति इत्युक्तम्। सूत्रे द्वे पदे स्तः। वतोः, वतोः इति वतु इति शब्दस्य उकारान्तस्य षष्ठीविभक्तेः एकवचनस्य रूपं भवति। वतोः। ततः इथुक्, इथुक् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। प्रत्ययः अयम्, अस्य इथ् इति अवशिष्यते। समीचीनं। ककारस्यापि संज्ञा भवति, उकारः उच्चारणार्थकः भवति। अत्र तदेव डट् इत्यस्य, तस्य पूर्णे डट् इत्यस्मात् डट् इत्यनुवर्तते सप्तम्यन्ततया। व्याख्याता कथयति पश्यन्तु। वतुबन्तस्य इथुगागमः स्यात् डटीत्यर्थः। वतुबन्तः वतुप्रत्ययः यत्तदेतेभ्यः परिमाणे वतुपु इति सूत्रम् अस्माभिः अचिरेणैव पठितं वर्तते। एवं खलु पाञ्चमिके प्रकरणे अथवा भवनाद्यर्थकप्रकरणे तत् सूत्रम् अस्माभिः पठितं। तत्र तस्य नाम वतुबन्तः वतुप्रत्ययान्तः यः शब्दः वर्तते तस्य डटि परतः इथुगागमः भवति इति प्रयोगः दीयते। यावत्तिथ इति। मूले पश्यन्तु। यावत्तिथः इति एकः प्रयोगः दत्तः। तस्य विग्रहं प्रदर्शयति व्याख्याता। किं कथयति? यावतां पूर्णः इति विग्रहः। यावत् इति वतुप्रत्ययान्तः, यद् शब्दात् वतुप्रत्ययः विधीयते। यत्तदेतेभ्यः परिमाणे वतुपु इति। यत् परिमाणम् अस्य यावत्, यत् परिमाणम् येषां यावताम्, एवं रीत्या तत्र विग्रहः अस्माभिः दृष्टः आसीत्, भवन्तः स्मरेयुः। समीचीनं। तर्हि तत्र उच्यते यावतां पूर्णः इति विग्रहः। एवं रीत्या तत्र विग्रहः क्रियते। यावत् इति वतुप्रत्ययान्तः वर्तते। वतुप्रत्ययान्तानां बहुगणवतुडतिसङ्ख्या इत्यनेन सङ्ख्यासंज्ञा भवति। तदेव अत्र स्मारयन् अस्ति व्याख्याता। बहुगणवतुडतिसङ्ख्या इति सङ्ख्यात्वात्, नाम सङ्ख्यात्वम् अस्ति इति कृत्वा तस्य पूर्णे डट् इति डटि, नाम तस्य पूर्णे डट् इत्यनेन डटप्रत्ययः भवति इति। अतः यावत् डट्, यावत् अ। समीचीनं। कथयति प्रकृते ऋथुक्, नाम प्रकृतिः या अस्ति, प्रकृतिः का अस्ति? यावत् इति अस्ति प्रकृतिः, तस्य इथुगागमः। इथुकः इथ् इति अवशिष्यते। यावत् इथ्, यावत्तिथ् अ, यावत्तिथ
सुप्रत्ययः सस्य ऋत्वविसर्गे यावत् इथः इति रूपं सिद्धं भवति। एवमेव तावत् इथः इत्यपि साधयितुं शक्नुमः। एतत् शब्दादपि वतुः भवति, अतः एतावतिथः यत्तद् एतद् एतेभ्यः खलु वतुः विहितः, अतः इमानि एतावन्ति रूपाणि अत्र अस्माभिः अन्यानि अपि ज्ञातव्यानि। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अग्रिमं सूत्रम् अत्र वयं पश्यामः। तच्च भवति एवं द्वेस्तीयः इति सूत्रम् असकृत् अस्माभिः प्राक्तनप्रकरणेषु श्रुतं वर्तते। विशिष्य विभाषातीयस्य ङित्सूपसङ्ख्यानमिति शब्दाधिकारे अजन्तपुल्लिङ्गप्रकरणे इदं वार्तिकं यदा पठितमासीत् तत्र द्वेस्तीयः इत्यस्य सूत्रस्यापि स्मरणम् अस्माभिः कृतं। द्वेस्तीयः त्रेस्तीयः इत्यादि। समीचीनं। प्रकृतसूत्रे द्वे पदे भवतः द्वे इति पञ्चमी विभक्तेः नैव द्वेः इति एकं पदं, पञ्चमी विभक्तेः एकवचनान्तमिदं पदं भवति। द्वि इति शब्दः अत्र मूलतः भवति। तीयः इति तत्र प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः नाम प्रकृतसूत्रं प्रति सङ्ख्याया गुणस्य निमाने मेट् इत्यस्मात् सूत्रात् सङ्ख्यायाः इत्यनुवर्तते। तस्य पूर्णे लट् इत्यस्मात् सूत्रात् तस्य अपि च पूर्णे इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमा द्वा इत्येते च अधिकाराः अत्र सम्बध्यन्ते, अत्र अनुवर्तन्ते। समीचीनं। तत्र कथयति व्याख्याता सूत्रार्थं द्विशब्दात् षष्ठ्यन्तात् पूरणे तीयप्रत्ययः स्यात् इत्यर्थः। षष्ठ्यन्तात् द्विशब्दात् तीय इति प्रत्ययः भवति। सम्यक्। पूर्णार्थे तर्हि द्वयोः पूर्णः एवं विग्रहः भविष्यति। द्वि इति षष्ठ्यन्तात् तीयप्रत्ययः द्वितीय मेलनेन द्वितीय मूले ग्रन्थकारेण उक्तं डटोपवादः। तस्य पूर्णे लट् इत्यनेन डट् प्राप्तः आसीत्, तस्य अयम् अपवादः, अतः द्वितीयः इत्येव प्रयोगः तत्र सिद्धो भवति। समीचीनं। द्वयोः पूर्णो द्वितीयः इति मूले अपि उक्तमेव इति एतावानेव च विशेषः अस्मिन् सूत्रे भवति। सम्यक्। अधुना वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं च सूत्रं वर्तते एवं त्रेः सम्प्रसारणं च इति। तत्र प्रथमं पदं भवति त्रेः इति। इदं पदं षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं भवति। सम्प्रसारणमिति प्रथमान्तं भवति, च इति अव्ययपदं भवति। सम्यक्। तत्र द्वेस्तीयः इत्यस्मात् सूत्रात् तीयः इत्यनुवर्तते। समीचीनं। किञ्च सङ्ख्यायाः गुणस्य निमाने मैट् इत्यस्मात् सङ्ख्यायाः इत्यनुवर्तते। तस्य पूर्णे लट् इत्यस्मात् सूत्रात् तस्य पूर्णे इति पदद्वयम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमा द्वा इत्येतत्तु अत्र सम्बध्यते एव। सम्यक्। किं कथयति व्याख्याता पश्यन्तु। त्रेस्तीयः स्यात्, नाम त्रि इति सङ्ख्यावाचकात् शब्दात् तीय इति प्रत्ययः भवति। समीचीनं। सम्प्रसारणं च इत्यर्थः। अपि च तस्य अपि च त्रि इति शब्दे सम्प्रसारणमपि भवति। यणः इक् सम्प्रसारणं, तत्र यणकः रेफः, तस्य इक् सम्प्रसारणत्वेन कः भविष्यति, ऋ इति वर्णः भविष्यति। समीचीनं। तृतीय इति मूले उक्तं खलु, तस्य विग्रहं प्रदर्शयति। त्रयाणां पूर्ण इति विग्रहः, त्रयाणां पूर्ण इति विग्रहः तत्र प्रदर्श्यते। अतः त्रि इत्यस्मात् शब्दात् तत्र
डट् प्रत्ययः त्रि डट् त्रि अ सम्यक्। ततः कथयति तीयप्रत्यये सति रेफस्य सम्प्रसारणं ऋकारः। नैव क्षन्तव्यः मया डट् न भवति, डटः अपवादः तीय भवति, एवं खलु। कथयति तीयप्रत्ययस्य नाम तीयप्रत्ययः परतः भवति, का स्थितिः जायते? त्रितीय रेफस्य सम्प्रसारणं ऋकारः। त्रि इत्यत्र यः रेफः वर्तते तस्य ऋ वर्णः सम्प्रसारणत्वेन आयाति। सम्प्रसारणम् अनेन एव सूत्रेण। सम्प्रसारणं च यणः इक् भवति। का स्थितिः जाता? त ऋ इ तीय सम्प्रसारणाच्चेति पूर्वरूपं, सम्प्रसारणाच्चेतेन पूर्वरूपं भवति। इ इति ऋवर्णे एव सम्मिलितः भवति, तस्यैव रूपं गृह्णाति। अतः तृतीय तृतीय। कथयति हलः इति दीर्घस्तु न भवति, एवं खलु। हलः इत्यनेन सूत्रेण प्रकृते दीर्घविधानं तु न शङ्कनीयं। तत्र कारणमपि अग्रे कथयति ढ्रलोपे इत्यतः अणः इति अनुवृत्तेः इति। तत्र हलः इति सूत्रं किं कथयति इति चेत् अङ्गावयवात् हलः परं यत्सम्प्रसारणं तदन्तस्य दीर्घः, एवं खलु। अङ्गावयवात् हलः परं, तर्हि अङ्गावयवः हल्कः त इति वर्तते, ततः परतः सम्प्रसारणं किं वर्तते? ऋ वर्तते, तदन्तस्य दीर्घः भवति इति तत्र उच्यते। परन्तु सः दीर्घः अत्र न भवति। कुतः न भवति? कथयति ढ्रलोपे इत्यतः अणः इत्यनुवृत्तेः। नाम ततः हलः इत्यत्र अणः इति अनुवर्तते। अतः सम्प्रसारणवर्णेषु यः अणवर्णः वर्तते तस्य एव हलः इत्यनेन दीर्घः भवति। ऋवर्णः तु अणवर्णः नास्ति। कुतः? यतः ढ्रलोपे पूर्वस्य दीर्घोणः इत्यत्र अणप्रत्याहारः पूर्वेण एव णकारेण गृह्यते। समीचीनं। न तु परणकारेण इति ढ्रलोपे इत्यत्र इत्यादिषु अस्माभिः पूर्वमपि असकृतपठितं वर्तते। अपि च परेण णकारः नाम ग्रहणकशास्त्रे एव स्वीक्रियते। अणुविधसवर्णस्य च प्रत्ययः इत्यत्र एव गृह्यते, न तु अन्यत्र इत्यपि तत्र समर्थव्यम्। समीचीनं। ततः तदेव तृतीय इति रूपं सिद्धं भवति। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तृतीयः इति रूपं लभामहे। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे ज्ञेयः। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते नित्यं शतादिमासार्धमाससंवत्सराच्च इति। तत्र सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः। सूत्रे नित्यम् इति एकं पदं प्रथमान्तं भवति। समीचीनं। ततः शतादिमासार्धमाससंवत्सरात् इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं रूपमिदं भवति। च इति अव्ययपदं भवति तृतीयं। तर्हि तत्र शतादिमासार्धमाससंवत्सराच्च इत्यस्य विग्रहः अपि कर्तव्यः। शतम् आदिः येषां ते शतादयः। समीचीनम्। इति शतादिशब्दस्य विग्रहः उक्तः आदौ। बहुव्रीहिः तत्र भवति। शतादयश्च मासश्च अर्धमासश्च संवत्सरश्च शतादिमासार्धमाससंवत्सरं तस्मात् शतादिमासार्धमाससंवत्सरात् इत्येवं तत्र पञ्चमी विभक्तिः अस्माभिः ज्ञेया। समीचीनं। ततः तत्र सूत्रस्य अर्थः कर्तव्यः। तदर्थमत्र किं किम् अनुवर्तते तद्द्रष्टव्यम्। नैव, अहम् अग्रे गतवान् वा इति।
मया अग्रिमम् एव सूत्रम् आरब्धं ततः प्राक्तनं सूत्रं तु त्यक्तं। ततः पूर्वं तु अन्यदेव सूत्रं वर्तते। क्षन्तव्यः श्रोतारः, प्राक्तनं सूत्रम् आरभे। विंशत्यादिभ्यस्तमडन्यतरस्याम् इत्यस्ति, अतीव मुख्यं सूत्रम्। अस्तु, तर्हि तत्र अस्य सूत्रस्य पदच्छेदं पश्यन्तु। अत्र विंशत्यादिभ्यः इति प्रथमं पदं भवति। पञ्चम्यन्तं, पञ्चमीविभक्तेः बहुवचनान्तमिदं भवति। तमट्, तमट् इति प्रथमान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। समीचीनं। तर्हि तत्र विंशत्यादिभ्यः इत्यत्र विग्रहः ज्ञेयः। विंशतिः आदिः येषां ते विंशत्यादयः। के सङ्ख्यावाचकाः ते शब्दाः। विंशत्यादिगणः नाम ततः अग्रे विद्यमानाः सङ्ख्याः, अपि च विंशतिः शब्दोऽपि। समीचीनं। ततः प्रकृतसूत्रं प्रति सङ्ख्यायाः गुणस्य निमानमेट् इत्यस्मात् सूत्रात् सङ्ख्यायाः इत्यनुवर्तते। तस्य पूर्णे डट् इत्यस्मात् सूत्रात् डट् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् प्रत्यर्थिताः समर्थानां प्रथमाद् वा इत्येते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। ततः प्रकृते सूत्रार्थः कर्तव्यः। सूत्रार्थः स्पष्टः, मूले अपि उक्तः। किम्? एभ्यः नाम विंशत्यादिभ्यः डटः तमडागमः वा स्यात्। नाम डटः तमडागमः विकल्पेन भवति इति भावः। एवं खलु? तत्र सूत्रार्थः उक्तः। व्याख्याता कथयति तमटि टकार इति। तमटप्रत्यये इत्यर्थः। यः टकारः अस्ति सः इति संज्ञकः भवति। मकारात् अकारः उच्चारणार्थकः, उच्चारणार्थः, सः उच्चारणार्थो वर्तते इति भावः। सम्यक्। ततः अग्रे कथयति व्याख्याता, अत्र पङ्क्तिविंशतिरिंशत् इत्यादि सूत्रं पठितं खलु। इति सूत्रानुक्रान्ताः एव विंशत्यादयः गृह्यन्ते। नाम तस्मिन् सूत्रे के के गृहीताः? पङ्क्ति 20, 30, 40, 50, 60, 70, 90 एवं खलु। तस्मिन् सूत्रे ये गृहीताः वर्तन्ते, तस्मिन् सूत्रे ये पठिताः वर्तन्ते विंशत्यादयः, ते एव अत्र गृह्यन्ते। न तु लोकप्रसिद्धाः एकविंशत्यादयः अपि। लोके एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः इति एवं रीत्या ये व्यवह्रियन्ते, तेन अत्र गृह्यन्ते। न तु लोकप्रसिद्धाद् विंशत्यादयः नाम एकविंशत्यादयोऽपि विप्रकर्षात् इति कैयटः इति कैयटेन उच्यते। एवं खलु? तत्र सः विप्रकर्षः इति कारणं कथयन्नस्ति। तत्र सन्निकृष्टविप्रकृष्टव्यभिचारि प्राधानिकमेदात् चतुर्धा इति नाम तत्र विप्रकृष्टशब्दस्य विप्रकर्षशब्दस्य अत्र का विवक्षा कैयटेन कृता स्यात् इति तु द्रष्टव्यं। नाम तत्र विप्रकर्षम् इति कारणं कथयति। प्रायः अहं चिन्तयामि, नाम विंशत्यादयः प्रकृते शास्त्रे यत्र पठिताः वर्तन्ते तेषामेव अत्र कर्षणं, नाम तेषामेव अत्र विंशत्यादित्वम् अवगन्तव्यं। न तु लोके एकविंशतिः, द्वाविंशतिः इत्यादयः ये व्यवह्रियन्ते तेषामपि इति भावः। कथयति एकविंशतितमः इत्यत्र तु तदन्तविधिना तमट् इति अग्रे वक्ष्यते। तर्हि अत्र 20, 30, 40, 50, 60, 70, 90 एते ये विंशत्यादयः, अपि च शतम् इत्यपि एते विंशत्यादयः ये पङ्क्तिविंशतिरिंशत् इत्यादि सूत्रे पठिताः वर्तन्ते, ते एव अत्र ग्राह्याः, अन्येन ग्राह्याः। तर्हि कथम् एकविंशतितमः, द्वाविंशतितमः इत्यादयः प्रयोगाः इति चेत् तेऽपि सिद्ध्यन्ति। तत्र तदन्तविधिः अग्रे वक्ष्यते, अचिरेण वक्ष्यते, तेषामपि सिद्धिः भविष्यति। सद्यः अत्र तु
विंशति इत्यस्मात् आदौ विकल्पेन डटः तमडागमं करिष्यामः। यद्यपि तत्र तदन्तविधेः विषयः अग्रे वक्ष्यते, परन्तु एकविंशतितमः इति प्रयोगः अत्रापि प्रकृते नाम प्रकृते अपि प्रदत्तः वर्तते इति भावः। सम्यक्। तर्हि आदौ रूपम् अस्ति तत्र विंशतितमः। कथं विग्रहः? विंशतेः पूरणः इति विग्रहः। इत्यस्मिन् अर्थे विंशति इत्यस्मात् शब्दात् डट् प्रत्ययः, विंशति डट्। विंशति डट् इत्यवस्थायाम् अस्य डटः विंशत्यादिभ्यस्तमडन्यतरस्याम् इत्यनेन सूत्रेण विकल्पेन तमडागमः। तमटः तम् इति अवशिष्यते। डटः आद्यवयवत्वेन एषः तिष्ठति आद्यन्तौ टकितौ इति शास्त्रबलात्। सम्यक्। अतः विंशति तम् आ, विंशतितम सुप्रत्ययः सस्य उत्तरविसर्गः सति विंशतितमः। स्त्रीलिङ्गे टित्वात्, यतः डट् टित् वर्तते, टित्वात् ङिब् भवति विंशतितमी। पुल्लिङ्गे क्षन्तव्यः नपुंसकलिङ्गे विंशतितमम् इति रूपं तत्र ज्ञेयम्। पक्षे तु तमट् न भवति, डडेव भवति। डटि सति तत्र तिविंशतेर्डिति इत्यनेन सूत्रेण डिति डटि परतः ति इत्यस्य लोपः भवति भस्य। अतः तकारेकारयोः सङ्घातरूपः ति इति लुप्यते। समीचीनम्। अतः विंश पुनः भत्वात् अ इत्यस्य लोपः भवति। विंश सुप्रत्ययः सस्य ऋत्वविसर्गे सति विंशः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। तत्र टेः इत्यनेन एव विंश इत्यत्र नाम ति इत्यस्य लोपानन्तरं टेः इत्यनेन विंश इत्यस्य अकारस्य लोपः कर्तव्यः वस्तुतः। स एव न्याय्यः। यथा डित् परकत्वं वर्तते खलु डटः डित्वं वर्तते। अतः तत्र विंश सुप्रत्ययः विंशः इति रूपं तत्र सिद्धं भवति। एकविंशतितमः एकविंशः नाम विंशाद्यन्तादपि डटि सति तमट् भवति विकल्पेन। अतः एकविंशतितमः एकविंशः। प्रक्रिया विंशतितमः इति वदेव, विंशतितमः विंशः इति वदेव। सम्यक्। आम्, परन्तु तदन्तादपि भवति इति अग्रे वक्ष्यते, तद् व्याख्यात्रा उक्तमेव। समीचीनम्। इति एतावान् विशेषः तत्र अस्मिन् सूत्रे भवति। इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति नित्यं शतादिमासार्थमाससंवत्सराच्च। अस्य विग्रहः पूर्वमुक्तः आसीत्, एवं खलु? पदच्छेदोऽपि उक्तः। नित्यमिति नपुंसकलिङ्गे शतादिमासार्धमाससंवत्सरात् इति पञ्चम्यन्तं भवति। नपुंसकलिङ्गे एव तदपि च इति अव्ययं भवति। तत्र शतम् आदिः येषां ते शतादयश्च मासश्च अर्धमासश्च संवत्सरश्च तेषां समाहारद्वन्द्वः शतादिमासार्थमाससंवत्सरं। तस्मात् शतादिमासार्धमाससंवत्सरात् इत्येवं रीत्या अत्र बहुव्रीहिगर्भसमाहारद्वन्द्वः वर्तते इति अस्माभिः ज्ञातव्यम्। समीचीनम्। ततः तत्र सूत्रार्थः अस्माभिः द्रष्टव्यः वर्तते। प्रकृते तद् विंशत्यादिभ्यस्तमडन्यतरस्याम् इत्यस्मात् सूत्रात् तमट् इत्यनुवर्तते, तमडित्यनुवर्तते। सङ्ख्यायाः गुणस्य निमाने मयट् इत्यस्मात् सूत्रात् सङ्ख्यायाः इत्यनुवर्तते। तस्य पूरणे डट् इत्यस्मात् च सूत्रात् इति समग्रमपि सूत्रमत्र अनुवर्तते। व्याख्याता सूत्रार्थं कथयन्नस्ति, तत्र पश्यामः। शतादिभ्यः मासात् अर्धमासात्, शतादिभ्यः नाम शतादयः ये सङ्ख्यावाचकाः शब्दाः वर्तन्ते तेभ्यः इत्यर्थः। अपि च मासात् अर्थात् मासशब्दात्, अर्धमासात् अर्थात् अर्धमासशब्दात्, संवत्सरात् संवत्सरशब्दात् इत्यर्थः। परस्य यः डट् तस्य डटः नित्यं तमडागमः स्यात् इत्यर्थः इति कथयति व्याख्याता।
तर्हि तत्र उदाह्रियते मूले पश्यन्तु तत्र शतस्य पूरणः शततमः एवं खलु अत्र नित्यतया तमडागमः भवति शतस्य पूरणः इत्यस्मिन् अर्थे डट् प्रत्ययः आदौ भवति तस्य अ अवशिष्यते तस्य तमडागमः तमटश्च तम् इत्येव अवशिष्यते सम्यक् अतः तत्र शततम सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शततमः इति प्रयोगः तत्र सिद्धः भवति समीचीनम् अग्रे कथयति व्याख्यातारम् आदौ पश्यामः ततः अन्यानि अपि उदाहरणानि साधयिष्यामः कथयति ननु षष्ठ्यादेश्च इत्युत्तरसूत्रेण अग्रे सूत्रं पठिष्यते षष्ठ्यादेश्च सङ्ख्यादेः नाम षष्ठ्यादेः नाम षष्ठ्यादिः यः शब्दः वर्तते नाम षष्ठितः आरभ्य यः संख्यावाचकः शब्दः वर्तते असङ्ख्यादिश्च यः वर्तते तस्मात् तमट् भवति तर्हि तेनैव सूत्रेण यतः शतशब्दः षष्ठ्यादिषु अन्तर्भवत्येव खलु अतः तेनैव सूत्रेण तमट् प्रत्ययः सिद्धः भवति शततमः इति प्रयोगः सिद्धः भवति कथयति शततमः सिद्ध्यति इत्यतः आह नाम तेनैव सिद्ध्यति इत्यतः आह इत्यतः कथयति किं कथयति एकशततम इति मूले एकशततमः अर्थात् कथयति असङ्ख्यादेः इति पर्युदासात् उत्तरसूत्रस्य नात्र प्रवृत्तिर्भावः नाम तत्र असङ्ख्यादेः इत्युक्तं क्व षष्ठ्यादेश्च असङ्ख्यादेः तर्हि शतशब्दस्तु असङ्ख्यादिः अङ्गीकुर्मः परन्तु एकशतशब्दः तु असङ्ख्यादिः नास्ति खलु वा न वा अतः सङ्ख्यादेः अपि तत्र डटः तमडागमः स्यात् इति एतदर्थं तत्र अस्य सूत्रस्य आरम्भः अत्र कृतः वर्तते अथवा तत्र शतशब्दः पठितः वर्तते इति भावः एवं खलु तदेव उक्तम् असङ्ख्यादेः इति पर्युदासात् नाम निषेधः उत्तरसूत्रस्य एकशत इति शब्दात् डटः तमडागमाय प्रवृत्तिः न भवति इति भावः एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति नैव अग्रे उदाहरणानि इतोपि सन्ति कथयति मासादेः अतैव डट् तत्र व्याख्याता अवतरणिकां कथयन् अस्ति पश्यन्तु ननु मासार्धमाससंवत्सरशब्दानां मासशब्दः अर्धशब्दः एवं खलु किम् उक्तवान् मासार्धमाससंवत्सर अत्र कथं विग्रहः कृतः आसीत् मास अर्धमास सत्यं मास अर्धमास अपि च संवत्सर इति एतेभ्यः शब्देभ्यः कथयति ननु मासार्धमाससंवत्सरशब्दानां मासशब्दस्य अर्धमासशब्दस्य संवत्सरशब्दस्य च इत्यर्थः सङ्ख्यावाचित्वाभावात् नाम सङ्ख्यावाचकत्वम् एतेषां नास्ति तेभ्यः डटः एव अप्रसक्तेः नाम तेभ्यः डट् प्रत्ययः एव न खलु भवति तस्य एव प्रसक्तिः अत्र न भवति तस्य कथं तमड् विधिः इत्यतः आह नाम तस्य तमड् विधिः कथं सम्भवति तस्य तमडागमः कथं वा सम्भवेत् इत्यतः आह अतः कथयति किं कथयति मासादेः इति मूले पश्यन्तु मासादेः अत एव डट् नाम सूत्रे मासादीनां मासशब्दस्य अर्धमासशब्दस्य संवत्सरशब्दस्य च अत्र तमटः विषयः तमडागमः खलु उक्तः तमडागमश्च डट एव भवति
एवं खलु। अतः अतः डट् परतः अपेक्षितः एव। अतः अस्मिन् सूत्रे मासार्धमाससंवत्सर इति एतेषां शब्दानां ग्रहणसामर्थ्यादेव अथवा तमटः विधानज्ञापकादेव अत्र डट् प्रत्ययः एभ्यः त्रिभ्यः शब्देभ्यः अपि ज्ञातव्यः इति भावः। कथयति मासतमः इति अग्रे कथयति मासस्य पूर्णः अर्धमासादिरवयवः इति। मासतमः तत्र मासस्य पूर्णः इति विग्रहे मास इत्यस्मात् शब्दात् डट् प्रत्ययः तस्य तमडागमः मासतम सुप्रत्ययः सस्य ऋत्वविसर्गे सति तत्र मासतमः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। ततः तत्र अग्रे व्याख्यात्रा उक्तम् अर्धमासतम इति तत्र विग्रहः उच्यते अर्धमासस्य पूर्णः तिथ्यादिः अवयवः इति। नाम मासस्य पूर्णः अर्धमासः तत्र अवयवः भवति, अर्धमासस्य पूर्णः तिथ्यादिः अवयवः तत्र भवति तस्मिन् विवक्षिते। अर्धमासस्य पूर्णः इति विवक्षायाम् अर्धमासशब्दादपि डट् प्रत्ययः भवति, तस्य च तमडागमः भवति। अतः अर्धमासतम सुप्रत्ययः सस्य ऋत्वविसर्गे सति अर्धमासतमः इति प्रयोगः सिद्धः भवति। मूले तत्र संवत्सरतमः इति अस्ति अग्रे। तत्र संवत्सरस्य पूर्णः मासादिरवयवः, संवत्सरस्य पूर्णः मासादिः भवति अवयवभूतः। अतः संवत्सरस्य पूर्णः इत्यस्मिन् अर्थे संवत्सर इत्यस्मात् शब्दात् डट् तस्य च तत्र तमडागमः संवत्सरतम ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति संवत्सरतमः इति प्रयोगः सिद्धः भवति। समीचीनम्। एतावान् विषयः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् आरभामहे। अग्रिमं सूत्रं वर्तते एवं षष्ट्यादेश्चासङ्ख्यादेः इति। सूत्रस्य पदच्छेदं पश्यामः। सूत्रे षष्ट्यादेः इति प्रथमं पदं भवति। इदं पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनं। षष्ट्यादेः च इति द्वितीयं पदम् अव्ययपदं भवति। असङ्ख्यादेः इति अपि पञ्चम्यन्तं पदं भवति। सम्यक् विग्रहः ज्ञेयः। षष्टिः आदिः यस्य सः षष्ट्यादिः तस्मात् षष्ट्यादेः बहुव्रीहिसमासः भवति। संख्या आदिः यस्य सः संख्यादिः न संख्यादिः असंख्यादिः तस्मात् असंख्यादेः। असंख्यादेः इत्यत्र बहुव्रीहि गर्भनय तत्पुरुषसमासो भवति। समीचीनम्। प्रकृतसूत्रं प्रति नित्यं शतादिमासार्धमाससंवत्सराच्च इत्यस्मात् सूत्रात् नित्यम् इत्यनुवर्तते। विंशत्यादिभ्यस्तमडन्यतरस्याम् इत्यस्मात् सूत्रात् तमट् इत्यनुवर्तते। तस्य पूर्णे डट् इति च सूत्रम् अत्र अनुवर्तते। समीचीनम्। तत्र व्याख्याता सूत्रस्य अर्थं कथयति। किं कथयति तत् पश्यन्तु। असङ्ख्यापूर्वपदात् षष्ठ्यादेः नाम षष्ठ्यादिः कीदृशमपेक्षितं यस्य आरम्भे संख्या न स्यात् परस्य षष्ठ्यादेः परस्य डटः नित्यं तमडागमः स्यादित्यर्थः। नाम डटः स्थाने नित्यतया तमट् इति आगमः भवति इति अस्य सूत्रस्य अर्थः भवति। समीचीनम्। अद्यतनपाठे तावत् वयम् एतावन्तमेव भागं पश्यामः। अत्रैव एतं पाठम् उपसंहरामः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।